यतो भूत्वा मम तात युधिष्ठिर। प्राञ्जलिः प्राह विप्रर्षिर्नाम संग्रहमादितः। उपमन्युरुवाच ब्रह्म प्रोक्तैर्ऋषि प्रोक्तैर्वेद वेदांग संभवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः। महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थ साधकैः ऋषिना दण्डिना भक्त्या कृतैर्वेद कृतात्मना यथोक्तैः साधुभिख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभं श्रुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं ब्रह्म ब्रह्म प्रोक्तं सनातनं वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयैनं भवन् देवं भक्तस्त्वं परमेश्वरं तेन ते श्रावयिष्यामि यत्तद् ब्रह्म सनातनं न शक्यं विस्तरात् कृत्स्नं वक्तुं सर्वस्य केनचित् युक्तैनापि विभूतीनामपि वर्षशतैरपि यस्यादिर्मध्यमन्तं च सुरैरपि न गम्यते कस्तस्य शक्नुयाद् वक्तुं गुणान् कार्त्स्न्येन माधव किन्तु देवस्य महतः संक्षिप्तार्थपदाक्षरं शक्तितश्चरितं वक्ष्ये प्रसादात् तस्य धीमतः अप्राप्य तु ततोऽनुज्ञान्न शक्यस्तोतुमीश्वरः यदा तेनाभ्यनुद्यातः स्तुतो वै स तदा मया अनादिनिधनस्याहं जगद्योनिर्महात्मनः नाम्नां कञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिनः वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणु नाम्नां च यं कृष्ण यदुक्तं पद्मयोनिना 10 नाम सहस्राणि यान्याः प्रपितामहः तानि निर्मथ्य मनसा दद्नो घृतमिवोद्धृतं गिरेः सारं यथा हेम पुष्पसारं यथा मधु घृतात् सारं यथा मण्डस्तथैतत्सारमुद्धृतं सर्वपापापहमिदं चतुर्वेद समन्वितं प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महत्